उमासहस्रं सप्तमं शतकं पञ्चविंशस्तवकः क्षेत्रमाला इन्द्रवज्रावृत्तम्। कन्याकुमारी सुतरां वदान्या मान्या समस्तैः प्रकृतेरनन्या आक्षेपकं सागरबुद्बुदानां हासं विधत्तां जगतः सुखाय। रक्षस्व चेतो मदमत्सरादे भिक्षस्य काले तनुरक्षणाय वीक्षस्व रामेश वधूपदाब्जं मोक्षस्व लाभे यदि तेऽभिलाषः। लोकस्व दूरीकृतभक्तशोकं हालास्यनाथे क्षणपुण्यपाकं भीतिः सखे चेद्भवतः पवित्रं ज्योतिर्विशेषं जलचारिनेत्रम्। यो लोकतीतामखिलाण्डराज्ञी मज्ञानविध्वंसविधानविज्ञाम् अम्बां परां जीवनलिङ्गशक्तिं भूयः सकायं न भवे लभेता। बिभ्रत्सहस्रं च मुखानि शक्तो वक्तुं गुणाङ्कः कः कमलालयस्य जन्मापि यत्र प्रभवेत् जनानां मुक्त्यै मुनीनामपि दुर्लभायै। व्याघ्राङ्घ्रिवाताशनपूजितस्य नाट्यस्थलीनायिकया शिवस्य नेत्रध्वभाजा शिवकामयोः मित्राणि कामाः फलिनो भवन्तु। आलोकते पीतकुचामयि त्वामालोलचित्ता मरुणाचलेयः निर्वेदवान् पर्वसुधांशुवक्त्रे सर्वे वशे तस्य भवन्ति कामाः। यः कुण्डलीपट्टणराजधानीं मालोकते कामपि कृत्तमस्तां निस्सारमानन्दकथाविहीनं संसारमेतं स जहाति बुद्ध्या। दृष्ट्वा वधूमादिपुरीश्वरस्य यो लोचनारोचकमाधुनोति तस्यान्तरङ्गं धुतसर्वसङ्गं भूयो भवारोचकमावृणोति। काञ्चीरमण्याः कुरुतां गृहस्थे क्वाडैर्मुदं कामपि किङ्किणीनां काञ्चीभुवः पुण्यपुरी यतीन्द्र त्वामम्बिकानामरवैद्धिनोतु। श्रीकालहस्तिस्थलदर्शनस्य कैलासवीक्षां पुनरुक्तिमाहुः ज्ञानं प्रदातुं चरणाश्रितेभ्यो ज्ञानाम्बिका यत्र निबद्धदीक्षा। श्रीशैलशृङ्गस्य विलोकनेन सङ्गेन हीनो भविता मनुष्यः धामास्ति यत्र भ्रमरालकायाः शास्त्रं भ्रमं तद्भ्रमराम्बिकायाः। तीरे विपश्चिद्वरपश्चिमाध्ये गोकर्णगां लोकय भद्रकर्णीं बुद्धिं शिवां सर्वमनोरथानां सिद्धिं च यद्वस्ति मनोधिगन्तुम्। धाम्नि प्रसिद्धे करवीरनाम्नि पुण्याभिधानां कृतसन्निधानां देवीं परां पश्यति यो विरक्तो मुक्तेः स पाणिग्रहणाय शक्तः। ज्ञाने दृढा ते यदि कापि काङ्क्षा नानेह संवित्रमुदाक्षिपेमं सेवस्य देवीं तुलजापुरस्थां नैव स्वरूपादितरे किलेयम्। गोपालिनी वेषभृतं भजस्व लीलासखीं तां भुवनेश्वरस्य इष्टुं हृदि स्थं तव हस्तगं स्यात्
कष्टं च संसारभवं न भूयः आराध्यते वैतरणी तटस्था येनेयमम्बा विरजोभिधाना आराधितं तेन समस्तमन्यत् सारोधरायामयमार्यगीतः सङ्कीयमानं स्थलमार्यवृन्दैर्वन्दारकाणां सरितस्तटेऽस्ति यः कालिकां पश्यति कालकेशीं तत्रास्य कालादपि नैव भीतिः नीलाचलं सिद्धसमूहसेव्यं लीलानिकेतं प्रवदन्ति यस्याः भद्रापरा काचन गुह्यमुद्रा कामेश्वरी सा भुवनस्य मूलम् माङ्गल्यगौरी पददर्शनस्य कत्ता तु भूत्वा सुकृतस्य भर्ता आचारपूतैरधिगम्यमग्र्यं स्थानं प्रपद्येत यतो न पातः वाराणसी शुभ्रगिरेरनूनं क्षेत्रं पवित्रं भुवनत्रयेऽपि अर्थे प्रजानां विदुतान्नपात्रा गौरी स्वयं यत्र विशालनेत्रा बृन्दारकारादितपादपद्मां नन्दामि मामिन्दुसमानवक्त्राम् आलोक्य विन्ध्याचलवासिनीं नालोचयेत् संसृतितो भयानि आनन्ददेहामिह मुक्तिसंज्ञां नारीं परीरब्धुमना मनुष्यः दूतीं वृणोतु प्रमथेश्वरस्य कान्तामवन्ती पुरनायिकान्ताम् यत्राचलच्छिद्रकृता सहाहं भ्रात्रा मुहुःखेलितवान् वनेषु तं सिद्धदेवर्षिनुतं स्मरामि कैलासमावासगिरिं जनन्याः पूर्णाम्बरे शीतकरेऽधिकारं बिभ्रत्यगेन्ध्रे धवले सलीला क्षेत्रेषु काश्यादिषु गुप्तशक्तिर्गौरीन्द्रवज्रासु च सन्निधत्ताम्। 15 स्तवकं समाप्तम्।